ओम नमो नमः सभापतिभ्यश्च वो नमो नमः श्रेभ्योष्पतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्धेभ्यश्च वो नमो नमः गुणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमः गुत्सेभ्यो गुत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमः त्र्यम्बकं विरामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयो बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं विरामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमयो बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सयवोषधीषयो रुद्रो विश्वाभवना विवेश तस्मै रुद्राय नमोऽस्तु नमोऽस्तु ह्येष्वेस्तु तन्वायो विश्वस्य क्षेति भेषजस्य यक्ष्वामहेशौ मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यमो शिवाभिमर्शनः ॐ शान्ति शान्ति शान्तिः त्रयो विगोषदिश्च मे पञ्च विगोषदिश्च मे सप्त विगोषदिश्च मे नव विगोषदिश्च एकत्रिगोषश्च मे त्रयस्त्रिगोषश्च मे दशश्च मे ष्टोलव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विषयत्रिकमेढ्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्जाग्ने धनवं विप्रयस्वास्मभ्यञ्जसो भगवाय जस्व गोभिरजष्टमयि ज्योतिषक्तं दवेन्द्र विष्णाराधपदये नमो गणपदये नमः प्रमथपद तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् शम्योर्णो देव्यभयन्नो वस्तु शिवादिश प्रदिश बुद्धिशो नामो विश्वतः परिपान्तु सर्वतः शान्तिः ॐ पृथिवी तच्छवेयमिति सर्वे करिष्ये नमः शिवाभ्यां नवयौवनाभ्यां परस्परः सृष्टमुखुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते यस्तु रुद्ररूपेभ्यः निखिलाश्रितशुभदायक नीराजनमिदो नीगुअखिलामरमुनिराजकाकरमङ्गलं दोकारमङ्गलम् ॐ नमः शिवाय गुरवे मङ्गलो ॐ मङ्गलं दोकारमङ्गलम् ॐ नमः शिवाय गुरवे मङ्गलो ॐ मङ्गलं सर्वभूतसमनाय मनोमनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वे